పశ్చిమ గోదావరి జిల్లా నర్సాపురం పాత బజార్ స్వరాజ్యారామం వీధిలో వేయించేసిన శ్రీ షిరిడి సాయి మందిర్ 30వ వార్షికోత్సవ వేడుకలు ఘనంగా నిర్వహిస్తున్నారు. ఇక ఈ ఉత్సవాలలో భాగంగా శ్రీ కొత్తపల్లి జానకిరామ్ శ్రీమతి శైలజ దంపతులు బాబావారికి పంచామృతాలతో అభిషేకం అనంతరం సహస్రనామ పూజా కార్యక్రమాన్ని నిర్వహించారు. गुरु साक्षात् परब्रह्म तस्मै श्री वरणे नमः। ओम मम आग्ने वर्षो विषगेश्वस्तवयत्तवेन्धानः गोविन्दाय नमः। शिवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा आजम्या ओम केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविन्दाय नमः। विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः शङ्करधनाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः निरुद्धापुरुषोत्तमदोक्षराजसिंहासराजः सिद्ध्यर्थं श्री सद्गुरु साईनाथ स्वामी देवता वार्षिकोत्सव शुभ संदर्भ समये श्री सद्गुरु साईनाथ स्वामी देवता अनुग्रह सिद्ध्यर्थं मम गृहे धन कनक वस्तु वाहन समृद्धि सिद्ध्यर्थं श्री महागणाधिपति पूजा करिष्ये कलशाराधनं करिष्ये अम्भपूर्णकलशमादाय कलशोऽन्तर्वेदस्सामवेदो यदर्वणः अङ्गे सहिताः सर्वे कलशां तस्मात्कृताः आकलशे एष धावदेव पवित्रे परिषज्यते भुक्तेर्यज्ञे समर्तते आपो वायुकं सर्वं विश्वाभूतान्याव प्राणाव आव पशव आवो नवावो अमृतमावस्सप्राणावो विराणावश्वराणावच्छन्दाकस्यावो ज्योतिकस्यावो अजोकस्यवावस्सत्यवावः सर्वा देवता आपो ऊर्ध्ववस्सुवरामो पुष्पतो ट्रीटमेंट श्रीयत्राय गंगे यमुने देव गोदावरी सरस्वती नर्मदे सिन्धुगामेरि जलेऽस्मिन् सन्निधिं कुरु आयान्त श्री महागणाधिपति पूजार्थं दुरितक्षयकारकाः कलशोदकेन देवम् आत्मानं पूजाद्रव्यानि सम्प्रोक्ष्य पुष्पं देवम् आत्मानं पूजाद्रव्यानि सम्प्रोक्ष्य पूजाद्रव्यानि सम्प्रोक्ष्य आत्मानंद संप्रोक्ष्य ओम असनेते पुनरस्मात् चक्षु पुनः प्राणमहिनो असनेते पुनरस्मात् चक्षु पुनः प्राणमहिनो देहभोगं जोगपस्येव सूर्यमुत्किरन्तापदमदे प्रयाणस्वस्ति अमृतं वै प्राण अमृतमावं प्राणानेव यथा स्तमनोपैते अमशविघ्नेश्वर प्राणप्रतिष्ठापन मुहूर्त शुभ मुहूर्तो अस्तु स्थिरो भवः
स्थिरो भव वरदो भव शुभगो भव सुप्रसन्नो भव स्थिरासनं कुरु समर्पयामि आयने देवरायने दूर्वारोहन्तु पुष्पणीः तदाश्च पुष्पणे गानसमुद्रस्य गृहाय मे अलङ्करणार्थं दूर्वाक्षते पुष्पैः पूजयामि ओम गम गणपतये नमः अनुకుంటూ 16 సార్లు అక్షతలు పూజ చేస్తూ ఉండండి ఓం గం సుముఖాయ నమః ఓం ఏకదంతాయ నమః ఓం కపిలాయ నమః ఓం గజకర్ణికాయ నమః ఓం లంబోదరాయ నమః ఓం వికటాయ నమః ఓం విఘ్నరాజాయ నమః ఓం గణాధిపాయ నమః ఓం ధూమకేతవే నమః ఓం గణాధ్యక్షాయ నమః ఓం బాలచంద్రాయ నమః ఓం గజాననాయ నమః ఓం వక్రతుండాయ నమః ఓం శూర్పకర్ణాయ నమః ఓం హేరంబాయ నమః ఓం స్కందపూర్వజాయ నమః ఓం సర్వసిద్ధిప్రదాయకాయ నమః శ్రీ మహాగణాధిపతయే నమః నానావిధ పరిమళపత్ర పుష్పాక్షత పూజాం సమర్పయామి భోగమాగ్రాపయామి వనస్పర్ధ్యర్వైర్దివ్యైర్నానాగంధైः సంయుతః वनस्पत्यर्वैर्दिव्यैर्नानागन्धैः संयुतः आग्नेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाग्रापयामि देवं दर्शयामि लक्ष्मीराष्ट्रस्वजामुकेतया माधगं प्रजापतिः सप्तदश्रीरस्तु समस्तसन्मङ्गलानि भवन्तु नित्यदश्रीरस्तु नित्यसन्मङ्गलानि भवन्तु हर नमः पार्वती पुत्र हर हर महादेव हर गोविंद नाम सुभगस्य गदन्तस्य कपिलो गजकर्णकः यदन्त देवाः तानि धर्माणि प्रथमान्यासन्देहनागं महिमानः सदन्ते यत्र पूर्वे साध्या सन्ति देवाः गणपतिं यथा स्नानं प्रवेशयामि शोभनार्थे पुनरागमनाय च पुनः सन्दर्शनाय च महाजनं समर्पयामि पुष्पं नीलचमन् पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि शिरस्नापयामि शुद्धोदकस्नानं समर्पयामि स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि कामयोभवस्थानपूर्जेतधादन महेरनाय चक्षते योगस्वतमोरसस्तस्य भासेतेनः उषदीरिवमातरः तस्मा अरङ्गमामवो यस्य क्षया इदन्वद आपो जनयथा जनः श्रीसद्गुरुदायनाथ स्वामिने नमः शुद्धविश्वतः भवावाजस्य संगते अप्सुमे सोमस्तद्विपदे संचतुष्पदे ओम शांति शांति शांतिः सहस्वतो वृत्वा अद्य दशदशाङ्गुलं पुरुष एवेदकं सर्वं यद्धूतं यच्च भव्यं उदामृतत्वस्येषाणः यथन्नेनातिरोहति एतावानस्य महिमा अतोऽध्यायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोऽर्धोदयत्पुरुषः आदोऽग्नन् पुरुषं वशम् तं यज्ञं बर्हिषि प्रोक्षन्नो पुरुषं जातमग्रतः तेन देवाः अयजन्त साध्यार्षयस्य ये तस्मात् विराडजायत सम्भृतं प्रषदाज्यं पशोगस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्यान् तस्मात् जाता अजावयः यत्पुरुषं यददुः प्रतिभाव्य कल्पयन् मुखं यमस्य गोबाहु काहूरो माता उद्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरो तदस्य यद्वयस्यः पद्भ्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजातमेवं विद्वानमृत एव भवति नान्यः पन्था अयनाय विद्यते धाता पुरस्ताद्यमदा जहार चक्रं प्रविद्वान् प्रतिरश्चतस्रः तमेवं विद्वानमृत एव भवति नान्यः पन्था अयनाय विद्यते अभ्यसम्बोधः पृथिव्यै रथाश्च विश्वकर्मणः समवस्थिताधि
तस्य त्वष्टा विदधध्रोपमेदे तत्पुरुषस्य विश्वमायं ब्राह्मं जनयन्तः देवा अग्रे तदब्रवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा सन्वसे ह्रीश्च ते लक्ष्मीश्च पत्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अस्मिनो व्याप्तम् इष्टं मनिषाना अमं मनिषाना सर्वं मनिषाना ॐ तच्छयोरावृणीमहे गानं यज्ञपदये देशदृष्टो प्रणयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेढुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रपञ्च धन्वनस्वमुभयोरात्रियोर्याम् इसेर्यसल्यानां मुखा शिवो न सुमना भव विद्यन्तनः कवर्तिनो विशल्योपानभागं पता अनेसन्नस्येष महापुरस्य निषङ्गतिः याते हेतुर्मे दुष्टवहस्ते बभूवनेतनुः अयास्मान् विश्वदस्ममयक्ष्मया परिभुज नमस्ते अस्माय तन्मनो हेतिरस्मान् पुनक्ति विश्वतः अधो यजुस्तवारे अस्मन्निधेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निगाभवस्य हेत्ये जगदां पतये नमो नमो रुद्राय ददाविने क्षेत्राणां पतये नमो नमः सोमाय हन्याय वनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वानजाय वृक्षाणां पतये नमो नमो भवन्तये वारिवस्कृताय औषधीनां पतये नमो नमो उच्चैर्यानेभ्यश्च वो नमो नमः स्वपद्योजाग्रभ्यश्च वो नमो नमस्तिष्ठद्योदावभ्यश्च वो नमो नमः सभाभ्यश्च सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः व्याधिनेभ्यो विविद्यन्तेभ्यश्च वो नमो नमो गणाभ्यस्त्रिगुम्भदेभ्यश्च वो नमो नमो विरोवेभ्यो विश्वरूपेभ्यश्च वो नमो महद्भ्यः दुर्लभेभ्यश्च वो नमो रथेभ्यो रथेभ्यश्च वो नमो रथेभ्यः रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षत्यो तदकारेभ्यश्च वो नमो नमः कुलारेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः विषकृभ्यो तन्मकृभ्यश्च वो नमो प्रभयभ्यश्वरेभ्यश्च वो नमो नमः श्वाभ्यश्वपतिभ्यश्च वो नमः नमो भवाय दरुद्राय नमः शर्वाय दवशपतये नमो नीलग्रीवाय श्रीगन्धाय नमः कवर्दिने दव्युक्तकेशाय नमः सहस्राक्षाय शतधन्वने नमो गिरिशाय विविष्टाय नमो मेढुष्टभाय देशपदे नमो ह्रस्वाय वामनाय नमो बृहदे वृषे गते नमो वृद्धाय संवृद्धने नमो अग्रयाय प्रध नम ऊर्म्याय वस्मन्याय नमः स्रोतस्याय द्वीप्याय नमो ध्येष्टाय गनिष्ठाय नमः पूर्वजाय वरजाय नमो मध्यमाय गल्भाय नमो जगन्याय बुध्नयाय नमः सोभ्याय वृषर्याय नमो याम्याय प्रेम्याय नमः उर्मर्याय धर्याय नमः श्लोक्याय वसान्याय नमो वन्याय लक्ष्याय नमः श्रवाय प्रतिश्रवाय नमः आशसेनाय नमो दृष्टवे प्रवृताय नमो दूताय प्रहिताय नमो नशङ्किने जेषुतिमते नमस्ते वेदाय धने नमः स्वायुधाय धन्वने नमः श्रुत्याय वद्याय नमः काट्याय नेप्याय नमः सूत्याय नरस्याय नमो नाट्याय वेदुक्ताय नमः सूत्याय नमः काट्याय जगत्परिहिष्टाय नमो हृदयाय निवेश्याय नमः काकुन्दत्याय दरदस्याय नमः शिष्याय हृत्याय नमो लोक्याय लोलभ्याय नमो ऊर्म्याय सूर्म्याय नमः प्रज्ञाय वर्णहन्याय नमो भगुरमाणाय विष्णवे नमः आख्यदे प्रख्यदे नमो भक्तिरेभ्यो देवानां हृदयेभ्यो नमः क्षेणकेभ्यो नमः विदन्तेभ्यो नमः आनिर्हदेभ्यो नमः आमीवत्येभ्यः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमवन्दनान् मृत्योर्मुक्षेयमाप्रदात् यो यदि मोहाय दास्यति सपापेयान् भवति सहस्रावर्तनात्तं दमनेन साधयेत् गन्धध्वारान्तरादर्शान् नित्यपुष्टाङ्गरीषणीम् ईश्वरीकं सर्वभूतानां तामिहोपक्वये श्रियम् दिव्यश्री चंदनं समर्पयामि श्री सद्गुरुसाईनाथ स्वामिने नमः दिव्यश्री चंदनं समर्पयामि इत्तदर्थर्वशिरो योधीते सब्रह्म भूयायल्वदे ससर्वविघ्नैर्नवाद्यते ससर्वदा सुखमेतते सपञ्चमहापादको भवादगात् प्रमद्यते सानगणपतिमभिषज्यति समाङ्गे भवति चतुर्ध्या मनस्रञ्जपति सविद्यावान् भवति इत्यदल्पनवाक्यम्
ब्रह्माद्याचरणं विद्याद् न विभेति कदाचनेति एते सहस्रव्या सर्वा नमयजामहे कृत्यवे स्वाहा नानान् ग्रन्थिरतिरुद्रो मामिषान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे वाहि नमो रुद्राय विष्णवे मृत्युर्मे वाहि नमो रुद्राय विष्णवे मृत्युर्मे वाहि नमो रुद्रा आवाहयामि आवाहनं समर्पयामि नवरत्नखचितं समर्पयामि हस्तयोर्गं समर्पयामि मुखे आचमनयं समर्पयामि शिरस्नाभयामि शुद्धोदकस्नानं समर्पयामि स्नानलायनाथस्वामिनः वस्त्रयज्ञं समर्पयामि कण्डकभरणानि समर्पयामि खण्डद्वारान्तरादर्शाः ओम श्री साई ब्रह्मणे नमः ओम श्री साई अर्थसद्गुरु ओम समर्थ सद्गुरवे नमः ओम श्री साई पराशक्तिये नमः ओम श्री साई घोषाय रूपाय नमः ओम श्री साई आनंद स्वरूपाय नमः ओम श्री साई आनंद स्वरूपाय नमः ओम श्री साई आनंद सद्गुरवे नमः श्री साई भक्त प्रियाय नमः श्री साई भक्तदाय नमः श्री साई वाद्यदाय नमः श्री साई इच्छिदाय नमः श्री साई इच्छ भाग्याय नमः श्री साई ईशानाय नमः श्री साई पुरुषाय नमः श्री साई शोभाय नमः श्री साई हरये नमः श्री साई सिद्धिये नमः श्री साई महादेवये नमः श्री साई सहसा भावे नमः श्री साई दीक्षाय नमः श्री साई निरजाय नमः श्री साई निर्गुणाय नमः श्री साई अव्यक्ताय नमः श्री साई पुरुषाय नमः श्री साई ईशानाय नमः श्री साई सुखवंशाय नमः श्री साई महाभुजाय नमः श्री साई सूर्याय नमः श्री साई भरत्ये नमः श्री साई सर्वदेवताय नमः श्री साई नारायण श्री साई आयाय नमः श्री साई अमानुषे नमः श्री రెండు దాంట్లో అది గిల్లు కూడా अमृतमस्तु ओम अपानाय स्वाहा ओम ज्ञानाय स्वाहा ओम दानाय स्वाहा ओम मनाय स्वाहा मध्ये मध्ये पानीयं समर्पयामि पानीयं समर्पयामि स्तोत्रं पानीयं उद्धाजमनयं समर्पयामि ताम्बूलं समर्पयामि अघोरे जयनीराजनं श्रेयातनो लक्ष्मीराक्षसजामुकेतया माजदंत्रजामते तत्तदत्रेरस्तु समस्तदन्तराजि यस्य दत्रेरस्तु नित्यतन्मङ्गलानि राजाधिराज योगिराज परब्रह्म श्री